संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने आकारांत स्त्रीलिंग शब्दों के बहुवचन रूपों का अभ्यास किया। इस पाठ में अन्यविध शब्दों का द्वितीय विभक्ति रूपों की जानकारी प्राप्त करेंगे। नमो नमः। वयं पूर्वतन पाठे अकारांत आकारांत शब्दानां द्वितीया विभक्तेः बहुवचन रूपाणि ज्ञातवन्तः। इदानीं तस्मिन् विषये एव पुनरपि अभ्यासं कुर्मः। यथा अहं ग्रन्थं पठामि। अहं ग्रन्थं पठामि। अहं ग्रन्थान् पठामि। अहं ग्रन्थान् पठामि। सुधाखण्डं स्वीकरोमि। सुधाखण्डान् स्वीकरोमि। सुधाखण्डं सुधाखण्डान्। ग्रन्थं ग्रन्थान्। छात्रं छात्रान्। वयम् इदानीम् एकम् अभ्यासं कुर्मः। अहं ग्रन्थं पठामि इति वाक्यं वदामि। भवन्तः अहं ग्रन्थान् पठामि इति द्वितीया विभक्तेः बहुवचनरूपं योजयित्वा पुनः उच्चारयन्तु। अहं पाठं पठामि। अहं मन्त्रं वदामि। अहं श्लोकं शृणोमि। अहं विषयं जानामि। अहं कोशं परिशीलयामि। उत्तमं, सम्यक् ज्ञातवन्तः। वयमिदानीं नूतनम् एकम् अभ्यासं कुर्मः। वयमिदानीम् एकं मृगालयं गच्छामः। तत्र किं किं वयं पश्यामः इति एकम् अभ्यासं कुर्मः। तत्र के के प्राणिनः सन्ति इति अत्र तेषां नामानि सन्ति। वयं कान् कान् पश्यामः इति एतस्य साहाय्येन अभ्यासं कुर्मः। यथा वयं सिंहान् पश्यामः। सिंहाः सिंहान्। भवन्तः वदन्तु। वयं सिंहान् पश्यामः। भल्लूकाः। वयं भल्लूकान् पश्यामः। व्याघ्राः। वयं व्याघ्रान् पश्यामः। सर्पाः। वयं सर्पान् पश्यामः। वानराः। वयं वानरान् पश्यामः। गजाः। वयं गजान् पश्यामः। गर्दभाः। वयं गर्दभान् पश्यामः। भवन्तः इदानीं वाक्यानि वदन्तु यत्र द्वितीया विभक्तिरूपाणि भवेयुः। भवती वदतु। बिडालः मूषकान् खादति। उत्तमम्। कृषिकः वृक्षान् छिनत्ति। पुनः वदतु। छिनत्ति। कृषिकः वृक्षान् छिनत्ति। अहं दीपान् नयामि। उत्तमम्। अहं मोदकान् खादामि। अहं चाकलेहान् ददामि। अहं हारान् आनयामि। उत्तमम्। अहं दन्तान् प्रक्षालयामि।
अहं शिक्षकान् पृच्छामि। उत्तमम्। अहं मृगान् पश्यामि। भक्तः देवान् नमति। उत्तमम्। वर्णकारः वर्णान् लेपति। लेपयति। वर्णकारः वर्णान् लेपयति। अहं श्लोकान् शृणोमि। अहम् आसन्दान् स्थापयामि। कुम्भकारः घटान् करोति। अहं सुधाखण्डान् क्रीणामि। उत्तमम्। अहं ग्रन्थान् स्थापयामि। सेवकः चषकान् प्रक्षालयति। उत्तमम्। अत्र एकः अभ्यासः अस्ति। वयं गृहे कान् कान् पालयामः? अत्र प्राणिनां नामानि सन्ति। एतेषां साहाय्येन एकम् अभ्यासं कुर्मः। यथा वयं शुकान् पालयामः। शुकाः शुकान्। भवन्तः वदन्तु। वयं शुकान् पालयामः। मयूराः। वयं मयूरान् पालयामः। मीनाः। वयं मीनान् पालयामः। वृषभाः। वयं वृषभान् पालयामः। शशाः। वयं शशान् पालयामः। अश्वाः। वयं अश्वान् पालयामः। कपोताः। वयं कपोतान् पालयामः। बिडालाः। वयं बिडालान् पालयामः। उत्तमम्। भवन्तः सर्वेपि पुल्लिङ्गविषये द्वितीयाविभक्तौ कथं रूपाणि भवन्ति, कथं प्रयोगः करणीयः इति सम्यक् ज्ञातवन्तः। इदानीम् अन्यम् एकम् अंशं जानीमः। ध्वनिमुद्रिकाः। ध्वनिमुद्रिकाः। अहं ध्वनिमुद्रिकाः स्थापयामि। अहं ध्वनिमुद्रिकाः स्थापयामि। सहने आगच्छतु। सान्द्रमुद्रिकाः। सान्द्रमुद्रिकाः नयतु। सहना काः नयति? सहना सान्द्रमुद्रिकाः नयति। उत्तमम्। अहं पठामि। पत्रिका अस्ति। अहं वार्ताः पठामि। अहं वार्ताः पठामि। अहं वार्ताः वदामि। वार्ताः वदामि। वार्तां वार्ताः। पत्रिकां वदन्तु। पत्रिकां कुञ्चिकां वाटिकां वार्तां ध्वनिमुद्रिकां सान्द्रमुद्रिकां पेटिकां। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। यथा अहं वार्ताः शृणोमि। वदतु। अहं ध्वनिमुद्रिकाः पश्यामि। उत्तमम्। अहं कुञ्चिकाः आनयामि। सम्पादकः विज्ञापिकाः मुद्रापयति। उत्तमं। पुनः वदतु। सम्पादकः विज्ञापिकाः मुद्रापयति। उत्तमम्। अहं
पेटिकाः उद्घाटयामि। अहम् अवकरिकाः क्षिपामि। उत्तमम्। अहं सान्द्रमुद्रिकाः ददामि। समीचीनम्। अहं सान्द्रमुद्रिकाः स्वीकरोमि। अहं सान्द्रमुद्रिकाः स्थापयामि। पिता कपाटिकाः क्रीणाति। उत्तमम्। अहं मालाः आनयामि। अहं वार्तां जानामि। वार्ताः जानामि। अहं वार्ताः जानामि। अहं वाटिकाः पश्यामि। उत्तमम्। अहम् उत्पेटिकाः अलङ्करोमि। उत्तमम्। शिक्षकः पत्रिकाः ददाति। उत्तमम्। अब आप जान गए होंगे कि आकारांत स्त्रीलिंग शब्दों का द्वितीय विभक्ति बहुवचन रूप मालाः, पत्रिकाः, लताः ऐसे होते हैं। द्वितीया विभक्तौ द्विवचनमपि अस्ति। तस्य रूपाणि वयं जानीमः। यथा वार्तां, वार्ते, वार्ताः। वार्तां, वार्ते, वार्ताः। वाटिकां, वाटिके, वाटिकाः। वदन्तु। वाटिकां, वाटिके, वाटिकाः। पेटिकां, पेटिकां, पेटिके, पेटिकाः। कपाटिकां, कपाटिकां, कपाटिके, कपाटिकाः। पत्रिकां, पत्रिकां, पत्रिके, पत्रिकाः। वार्ते, पत्रिके, पेटिके इत्यादीनि द्वितीया विभक्तेः द्विवचनरूपाणि। तेषां प्रयोगः एवं भवति। यथा अहं वार्ते शृणोमि, अहं पत्रिके ददामि, अहं वाटिके गच्छामि। अहम् अङ्कनीं दर्शयामि, अङ्कनीं दर्शयामि। अङ्कनीः दर्शयामि, अङ्कनीः दर्शयामि। अङ्कनीं, अङ्कनीः। लेखनीम्, अहं लेखनीं गृह्णामि, अहं लेखनीः गृह्णामि। लेखनीः गृह्णामि। लेखनीं, लेखनीः। कूपीं, कूपीं, सखीं, घटीं, सूचीं, सूचीः, सूचीं, चालनीं, वेल्लनीं, दर्वीं, कर्तरीं, वेल्लनीं। अत्र वेल्लनीः, कर्तरीः इत्यादीनि रूपाणि द्वितीया विभक्ति बहुवचन रूपाणि। एतेषां प्रयोगः एवं भवति। यथा अहं सूचीं क्रीणामि, अहं सूचीः क्रीणामि, सूचीः क्रीणामि। अहं दर्वीः स्थापयामि, अहं सखीः आह्वयामि। एवं प्रयोगः भवति। सूचीं, दिनदर्शिनीं, केशसूचीं, गौरी, नदी, लेखनी आदि शब्दों का बहुवचन रूप गौरीः, नदीः, लेखनीः ऐसे होते हैं।
सर्वश्रेष्ठतां विन्दामि विद्याभ्यासाचार विचारे सर्वश्रेष्ठतां विन्दामि अहं प्रभाते उत्तिष्ठामि माता पितरौ प्रणमामि अहं प्रभाते उत्तिष्ठामि माता पितरौ प्रणमामि देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि अहं प्रभाते उत्तिष्ठामि माता पितरौ प्रणमामि अहं प्रभाते उत्तिष्ठामि माता पितरौ प्रणमामि देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि अहं प्रभाते उत्तिष्ठामि माता पितरौ प्रणमामि अहं प्रभाते उत्तिष्ठामि माता पितरौ प्रणमामि अहं प्रभाते उत्तिष्ठामि माता पितरौ प्रणमामि अहं प्रभाते उत्तिष्ठामि माता वयम् इदानीम् एकं सुभाषितं शृणुमः। सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि छेदेऽपि चन्दनतरुः छेदेऽपि चन्दनतरुः सुरभयति मुखं कुठारस्य सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि छेदेऽपि चन्दनतरुः सुरभयति मुखं कुठारस्य मुखं सुरभयति वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य तात्पर्यम् एवम् अस्ति। लोके तावत् मनुष्याणां स्वभावः एषः यत् यदा सः स्वयं कष्टम् अनुभवति आपद्ग्रस्तो वा भवति तदा सः कुपितः भवेत् दुःखितो वा भवेत्, किन्तु सत्पुरुषाणां स्वभावः न तादृशः। ते सर्वदा परोपकारे एव निरताः सन्तः स्वस्य नाशसमये अपि कमपि विकारं न प्राप्नुवन्ति। तत् कथम् इति कविः एकेन उदाहरणेन विशदीकरोति। यथा चन्दनवृक्षः छेदनसमये अपि स्वस्य स्वभावं सहजगुणं सुगन्धं न त्यजति, अपि च छेदनार्थम् उपयुक्तं कुठारम् अपि सुगन्धयुक्तं करोति। तथैव सज्जनाः अपि स्वस्य नाशसमये अपि परोपकारबुद्धिं न त्यजन्ति। इस सुभाषित का अर्थ यह है कि परहित करने वाले सत्पुरुष अपने विनाश काल में भी किसी तरह का विकार नहीं पाता है। जैसे चंदन का पेड़ जो अपने को काटने वाले कुल्हाड़ी का मुख भी सुगंधित कर देता है। अहमिदानीम् एकां कथां कथयामि। कस्मिंश्चित् ग्रामे बहुकालपर्यन्तम् अनावृष्टिः आसीत्। भूमिः शुष्का जाता, पानजलस्य अपि अभावः जातः। तदा ग्रामीणाः सर्वे अपि दैवज्ञस्य समीपं गत्वा विचारितवन्तः। दैवज्ञः ग्रहगतिं परिशील्य न केवलम् अस्मिन् वर्षे आगामि 3 वर्षपर्यन्तम् अपि वृष्टिः न भविष्यति इति उक्तवान्। तत् श्रुत्वा ग्रामीणाः सर्वे जीवनार्थं यत्र कुत्रापि गतवन्तः। सः ग्रामः एव निर्जनः जातः।
परन्तु तस्मिन्नपि काले तस्य ग्रामस्य एकः कृषिकः तत्रैव स्थितवान् आसीत्। जलाभावे अपि सः स्वशुष्कक्षेत्रं प्रतिदिनं कर्षन् आसीत्। एकदा एकः मेघः आकाशे सञ्चरन् आसीत्। सः कृषिकं दृष्ट्वा एवम् अपृच्छत्, हे कृषिक, अत्र 3 वर्षपर्यन्तं वृष्टिः न भविष्यति इत्येषा वार्ता भवता किं न श्रुता? तेन कारणेन एव सर्वे ग्रामीणाः यत्र कुत्रापि गताः, किन्तु भवान् एकः अत्रैव स्थित्वा इदं शुष्कक्षेत्रं कर्षति, किम् एतत् इति। तदा कृषिकः अवदत्, सर्वे विषयाः मया ज्ञाताः एव, किन्तु 3 वर्षं यावत् यदि अहं कृषिकार्यं न करोमि तर्हि यदा 3 वर्षानन्तरं वृष्टिः भविष्यति तदा मम कृषिकार्यं विस्मृतं भवेत्। तावता मम क्षेत्रकर्षणस्य अभ्यासः एव नष्टः भवेत्। अतः एव अस्य कार्यस्य विस्मरणपरिहारार्थम् इदानीमपि कर्षामि इति। तत् श्रुत्वा मेघः साधु साधु इति वदन् अचिन्तयत्, यदि अहं 3 वर्षं यावत् न वर्षामि, वर्षणं मयापि विस्मृतं भवेत्। अतः इदानीमेव वर्षामि इति। ततः सः झटिति सर्वान् मेघान् आहूय सर्वेपि शीघ्रं वर्षन्तु इति प्रार्थितवान्। तदा सर्वत्र सुवृष्टिः जाता। सर्वेपि ग्रामीणाः सन्तोषेण स्वक्षेत्रे कार्याणि आरब्धवन्तः। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।